ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಅಥ ಪರ್ಜನ್ಯ ಸೂಕ್ತಂ. अच्छावदतपसङ्गीर्भिराभिस्तु हि पर्जन्यन्नमसा विवास कनिक्रदद्वृषभो धीरदानूरेतो दधात्योषधीषु गर्भम् विवृक्षान् हन्त्युत हन्ति रक्षसो विश्वं विभाज भुवनं महावधात् उतानागा ईशते वृष्ण्यावतो जत्पर्जन्यस्तनजन्हन्ति दुष्कृताः रथीवकषयाश्वाङ्गभिक्षिपन्नाविर्दूतान् कृणते वर्ष्याः दूरात् सिंहस्य स्तनथा उदीरते जत्पर्जन्यः कृणते वर्ष्या अन्नभाः प्रवातावान्ति पतजन्ति विद्युत उदोषधीरजिहते पिन्वते स्वाहा इरा विश्वस्मै भुवनाय जायते जत्पर्जन्यः पृथिवीं रेतसावती यस्यौ व्रते पृथिवी नन्नमीति यस्यौ व्रते शफवर्जर्भुरीति यस्यौ व्रत ओषधीर्विश्वरूपाः स नः पर्जन्यमहिषर्म यच्छा दिवो नो वृष्टिं मरुतोररीध्वं प्रपिन्वत वृष्णो अश्वस्य धाराः अर्वाङ्गेतेन स्तनजित्नुने ह्यपो निषिञ्चन्नसुरः पितानाः अभिक्रन्दस्तनजगर्भमाधा उदन्वता परिदीजारथेन धृतिं सुकर्षविषितन्यञ्चं समाभवन्तूत्वतो निपादाः महान्तं कोशमुदचानिषिञ्चस्यन्दन्ताङ्कुल्या विषिताः पुरस्तात् घृते नद्यावा पृथिवी व्यन्धि सुप्रपाणं भवत्वग्न्याभ्याः यत्पर्जन्यकनिक्रतस्तनजन्हंसि दुष्कृताः प्रतीदं विश्वं मोदते यत्किञ्च पृथिव्यामधी अवर्षीर्वर्षमुदुषो गृभाजा कर्धन्वान्यत्येतवाऊ अजीजन ओषधीर्भोजनाजकमुत प्रजाभ्यो विदो मनीषाम् तिस्रो वाचः प्रवदज्योतिरग्राजा एतद्दुह्रे मधुदोघमूधाः स वत्सं कृण्वन् गर्भमोषधीनां सद्यो जातो वृषभोरोरवीति यो वर्धन ओषधीनां यो अपायो विश्वस्य जगतो देव ईशे सत्रिधातु शरणं शर्मयं सत्रिवर्तुर्ज्योतिस्वभिष्ट्या अस्मे स्तरीरत्वद्भवति सूत उत्पद्यथा वशं तन्वञ्चक्र एषः पितुः पयः प्रतिगृह्णाति माता तेन पिता वर्धते तेन पुत्रः यस्मिन् विश्वानि भुवनानि तस्थुस्तिस्रोऽद्यावस्त्रेधा सस्रुरापाः त्रयः कोशास उपसेचनासो मध्वश्चोतन्त्यभितो विरप्शम् इदं वचः पर्जन्याय स्वराजे हृत अस्त्वन्तरं तज्जुजोषते मयो भुवो वृष्टयः सन्त्वस्मे सुपिप्पला ओषधीर्देवगोपाः सरेतोधा वृषभः शश्वतीनां तस्मिन्नात्मा जगतस्तस्थुषश्च तन्मरुतं पातु शतशारदाय यूयं पात स्वस्तिभिः सदा नः पर्जन्याय प्रकायत दिवस्पुत्राय मीळ्हुषे
स नोजवसमिच्छतु यो गर्भमोषधीनां गवां गृणोत्यर्वताम् पर्जन्यः पुरुषीणाम् तस्मा इदास्ये हविर्जुहोता मधुमत्तमम् इलान्नः संयतं करते संवत्सरं शशजाना ब्राह्मणा व्रतचारिणाः वाचं पर्जन्यजिन्वितां प्रमण्डूका अवादिषुः दिव्या आपो अभियदे नमाजन्द्रतिन्न शुष्कं सरसीशजानम् गवामहनमाजुर्वत्सिनीनां मण्डूकानां वग्नुरत्रासमेति यदि इमेनाङ्गुशत अभ्यवर्षीतृष्यावतः प्रावृष्यागतायाम् अक्खलीकृत्या पितरन्न पुत्रो अन्यो अन्यमुपवदन्तमेति अन्यो अन्यमनुगृह्णात्येनो रपां प्रसर्गयदमन्दिशाताम् मण्डूको यदभिवृष्टः कनिष्कन् पृश्निः सम्पृङ्क्ते हरितेन वाचम् यदेषामन्यो अन्यस्य वाचं शाक्तस्येव वदति शिक्षमाणः सर्वं तदेषां समृद्धेव पर्वजत्सु वाचो वदथनाध्यप्सु गोमायुरेको अजमायुरेकः पृश्निरेको हरित एक एषाम् समानन्नाम बिभ्रतो विरूपाः पुरुत्रावाचं पिपिशुर्वदन्तः ब्राह्मणासो अतिरात्रेण सोमे सरो न पूर्णमभितो वदन्तः संवत्सरस्य ततः परिष्ठजन्मण्डूकाः प्रावृषीणं बभूव ब्राह्मणासः सोमिनो वाचमक्रत ब्रह्म कृण्वन्तः परिवत्सरीणम् अध्वर्यवो घर्मिणः सुष्मिताना आविर्भवन्ति गुह्यान केचित् देवहितिञ्जुगुपुर्द्वादशस्य ऋतुन्नरो न प्रमिनन्ति एते संवत्सरे प्रावृष्यागतायां तप्ता घर्मा अश्नुवते विसर्गम् गोमायुरदादजमायुरदात् पृश्निरदाद्धरितो नो वसूनि गवां मण्डूका ददतः शतानि सहस्रसावे प्रतिरन्त आयुः उपप्लवतमण्डूकी वर्षमावदतादुरी मध्ये ह्रदस्य प्लवस्य निगृह्य चतुरः पदः प्रदेवत्रा ब्रह्मणे गातुरे त्वपो अच्छा मनसो न प्रयुक्ति महीं मित्रस्य वरुणस्य धासिं पृथुज्रजसेरीरधासु वृत्तिम् अध्वर्यवो हविष्मन्तो हि भूताच्छापयितो शतीरुषन्तः अवजाश्चष्टे अरुणस्सु पर्णस्तमास्यध्वमूर्मिमद्यासु हस्ताः अध्वर्यवोपयिता समुद्रमपान्नपातं हविषा यजध्वम् स वो दददूर्मिमद्यासु पूतं तस्मै सोमं मधुमन्तं सुनोता यो अनिध्मोदीतजदप्स्वा अन्तर्यं विप्रास ईळते अध्वरेषु अपान्नपान्मधुमतीरपोदायाभिरिन्द्रो वावृधे वीर्याजा जाभिः सोमो मोदते हर्षते च कल्याणीभिर्युपतिभिर्नमर्याः ता अध्वर्यो अपो अच्छापरे हि यता आसिञ्चा ओषधीभिः पुनीतात्
ये वेद्योने युवतजो नमन्तजति मुषन्नुषतीरेत्यच्छा संजानते मनसा सञ्चिकित्रे ध्वर्जवोऽधिषणापश्च देवीः यो वो वृताभ्यो अकृणोतु लोकै यो वो मह्या अभिशस्तेरमुञ्चत् तस्मा इन्द्राय मधुमन्तमूर्मिन्देवमादनं प्रहिणोतनापः प्रास्मै हिनोत मधुमन्तमूर्मिङ्गर्भो यो वस्सिन्धवो मध्व उत्साह घृतपृष्ठमेद्यमध्वरेष्वापो रेवते शृणुताहवं मे तं सिन्धवो मत्सरमिन्द्रपानमूर्मिं प्रहेतज उभे इजर्ति मदच्युतमौषानन्नभोजां परित्रितन्तुं विचरन्तमुत्सम् आवरवृततीरधनुद्वितारा गोषुजुधो न निजमञ्चरन्तीः ऋषे जनित्रीर्भुवनस्य पत्नीरपोवन्दस्व सवृधः स योनीः हिनोतानो अध्वरन्देव जज्या हिनोत ब्रह्म सनजेधनानाम् ऋतस्य योगे विश्यध्वमूतसृष्टिवरीर्भूतनास्मभ्यमापः आपो रेवतीः क्षयथा हिमस्वः कृतं च भद्रं बिभृतामृतं च राजस्तस्थस्वपत्यस्य पत्नी सरस्वती तद्गृणते वयोधात् प्रतिजतापो अदृश्यमाजतीर्घृतं भजांसि बिभ्रतीर्मधूनि अध्वर्युभिर्मनसा संविधाना इन्द्राजसोमं सुषुतं भरन्तीः येमा अग्मन् रेवतीर्जीवधन्या अध्वर्यवः सादजता सखायः निबर्हिषि धत्तन सोम्या सोपान्नप्त्रा संविधाना स एनाः आग्मन्नाप उशतीर्बर्हिरेदन्यध्वरे असदं देवयन्तीः अध्वर्यमस्तु नुतेन्द्राजसो मम भूतुमस्तु शका देवयज्ञा ॐ शान्तिः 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 हरिः ॐ